गृणिः पातु शिरोदेशम् सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुतिम् पातु दिवाकरः घ्राणम् पातु सदा भानुः मुखम् पातु सदा रविः जिह्वाम् पातु जगन्नेत्रः कण्ठम् पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयम् पातु भानुमान् मध्यम् पातु सुसप्ताश्वो नाभिम् पातु नभोमणिः द्वादशात्मा कटिम् पातु सविता पातु सक्तिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु तिशाम्पतिः पादौ पातु दिनमणिः पातु मित्रोऽखिलम् वपुः आदित्यकवचम् पुण्यम्